चतुर्दश अध्याय गुणत्रयो विभाग योग। श्री भगवान उवाच परं भूय प्रवक्ष्यामि ज्ञानानं ज्ञानमुत्तमम् आयज्ञत्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य ममोषाधर्ममागतः सर्गयोऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। मम योनिर्महद्ब्रह्मो तस्मिन् गर्भं ददाम्यहं सम्भवो सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासां ब्रह्ममहद्योनिरहं बीजप्रदः पिता। सत्तं रजस्तम इति गुणा प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सतं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन चानघ। रजोरागात्मकं विद्धि तृष्णासंगसमुद्भवम् तन्निबध्नाति कौन्तेयो कर्मसंगेन देहिनम्। तमस्तज्ञानजं विद्धि मोहनं सर्वदेहिनम् प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्तं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्तं भवति भारत। रजः सत्तं तमश्चैव तमः सत्तं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाशोपजायते। ज्ञानं यदा तदा विद्याद्धि वृद्धं सत्यमित्युत। लोभः प्रवृत्तिरारम्भ कर्मणामशमस्पृहा रजसेतानि जायन्ते विवृद्धे भरतशर्भ। अप्रकाशय प्रवृत्तिश्च प्रमादोमोहो एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृ तदुत्तमो विदां लोकान् मलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमोषि मूढयोनिषु जायते। कर्मणः सुकृतो साहु सात्विकं निर्मलं फलं रजसस्तु फलं दुष्कर्मज्ञानं तमसो फलम्। सत्तात् संजायते ज्ञानं रजसो लोभो एव च प्रमादो मोहो तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्तस्थमुद्धे तिष्ठन्ति राजसा जघन्यगुणो वृत्तस्था अधोगच्छन्ति तामसा। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टायोऽनुपश्यति गुणेभ्योश्च परं वेत्ति मद्भावं स्वयोऽधिगच्छति। गुणानेतान् तीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तोऽयमृतमश्नुते। अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् तीतो भवति प्रभो। किमाचारः कथं चैतां स्त्रीन् गुणानिति वर्तते।
श्रीभगवानुवाच प्रकाशञ्च प्रवीतिञ्च मोहमेव च पाण्डव न दिष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो वदासीनो गुणैर्न विचाल्यते गुणावर्तन्तो इत्येवम् ओयावतिष्ठति निङ्गते समो दुःखो सुखो स्वस्थ समालोष्टास्म काञ्चन तुल्यप्रिया प्रियो धीरस्तुल्यो निन्दात्मसंस्तुति मानपमानयोस्तुल्योस्तुल्यमित्रारिपस्कयो सर्वारम्भा परित्यागी गुणातीता स उच्यते माञ्चयो य व्यभिचारेण भोक्तियोगेन सेवते सगुणान् समतीतैतान् ब्रह्मभुवय कल्पते ब्रह्मणो हि प्रतिष्ठाय हममृतस्य यस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। ॐ नमो भगवते वासुदेवाय। इति गुणत्रयो विभागयोगो नामो 14 अध्याय सम्पूर्णम्।